वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतं याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः अद्य नवाह्निक महाभाष्ये प्रत्याहाराह्निके ऋलुक् सूत्रे लुकारोपदेशस्य प्रयोजनानि प्रथम प्रयोजन निराकरणञ्च इति पाठ्यांशम् अध्यापयामि। अस्य पाठ्यांशस्य मुख्याः अंशाः भवन्ति लुकारोपदेशः किमर्थः इति। लुकारोपदेशस्य किं प्रयोजनम् इति प्रश्नः। अयं प्रथमः अंशः। ततः द्वितीयः अंशः, सन्ति बहवः वर्णाः केवलं लुकारस्यैव प्रयोजनं कुतः अन्विष्यते इति अयं द्वितीयः अंशः। तृतीयः अंशः, लुकारोपदेशस्य प्रयोजन प्रतिपादनम्। प्रथमं प्रयोजनं तत्र किमुक्तं, यदृच्छा अशक्तिजानुकरण प्लुत्याद्यर्थः इति। प्रथमं प्रयोजनं यदृच्छा शब्दार्थः इति, तस्य प्रतिपादनं सोदाहरणम्। द्वितीयं प्रयोजनं अशक्तिजानुकरणार्थः। अशक्त्या केनचित् किञ्चिदाह तत्र लुकारघटित शब्द प्रयोगे अच्कार्य संपादनं प्रयोजनम् इति एवं रीत्या उच्यते। तत् प्रयोजनं द्वितीयं भवति। तृतीयं प्रयोजनं प्लुत्याद्यर्थः। प्लुत्यादि इत्युक्तं नाम प्लुतः, द्विर्वचनं, स्मरितः, एतेषां सोदाहरणं प्रतिपादनम्। अन्तिमः अंशः प्रथम प्रयोजन निराकरणम्। कथं न सन्ति यदृच्छाः शब्दाः इति यदृच्छा शब्दानां निराकरणं कृतम्। यदि यदृच्छा शब्दाः न सन्ति तर्हि प्रथम प्रयोजनमपि निराकृतमेव भवति इति। एवं रीत्या अस्य पाठ्यांशस्य एते मुख्याः अंशाः। उपोद्घातः। माहेश्वर सूत्रेषु द्वितीयं सूत्रं भवति ऋलुक् इति। तत्र सूत्रस्य व्याख्यानस्य आरम्भः अध लुकारोपदेशः किमर्थः इति। लुकारोपदेशस्य अर्थात् उपदिष्टस्य लुकारस्य किं प्रयोजनम् इति प्रयोजनं पृच्छति। ततः तत्र संशयः कृतः, अयिवु रु एवं रीत्या अन्ये वर्णाः सन्ति किल, अन्येषां वर्णानां सत्वे तान् परित्यज्य केवलं लुकारोपदेशस्यैव प्रयोजनं कुतः पृच्छ्यते इति तटस्थस्य कस्यचित् प्रश्नः। एवं स्थिते प्रश्नकर्ता नाम लुकारोपदेशः किमर्थः इति प्रश्नकर्ता वर्तते किल। प्रश्नकर्ता तस्य समाधानं वदति, अल्पीयांसः लुकारस्य प्रयोगाः। अल्पीयांसः, असंख्याकाः प्रयोगाः सन्ति, अन्येषां लुकारस्य तावत् अल्पाः प्रयोगाः वर्तन्ते। यदि वर्तते चेत् केवलं क्लुप् धातुस्थः। कथं कृपोरोलः, कृप् धातोः ऋकारस्य लिकारः विधीयते तर्हि क्लुप् इति भवति। अच्कार्य दृष्ट्या कृपोरोलः इति लुत्वस्य असिद्धत्वेन ऋकार एव वर्तते। अतः
ऋकारस्यैव अच्कार्याणि ऋकारबुद्ध्या अच्कार्याणि प्रवर्तन्ते किल अतः लुकारोपदेशः किमर्थः इति मया पृच्छ्यते इति प्रश्नकर्ता समाहितम्। प्रश्नकर्ता लुकारोपदेशः किमर्थः इति पृष्टवान् किल तस्य यदृच्छा शब्द अशक्तिजानुकरण प्लुत्याद्यर्थः इति प्रयोजनत्रयं प्रतिपादितम्। यदृच्छा शब्दार्थः लुकारोपदेशः, अशक्तिजानुकरणार्थः लुकारोपदेशः, प्लुत्याद्यर्थश्च लुकारोपदेशः। यदृच्छा शब्दाः नाम संज्ञा शब्दाः। संज्ञा शब्देषु लुकारः वर्तते तत्र लुकारस्य अस्त्वप्रयुक्तकार्य संपादनाय लुकारोपदेशः आवश्यकः इति एकं प्रयोजनम्। द्वितीयं प्रयोजनम् अशक्त्या कश्चित् लुकारघटितं शब्दं प्रयुङ्क्ते तत्र लुकारस्यापि अच्कार्य संपादनम् आवश्यकम् इति द्वितीयं प्रयोजनम्। तृतीयं प्रयोजनं प्लुत्याद्यर्थः। प्लुतः गुरोरनृतोऽनञ्चस्याप्येकैकस्य प्राचाम् इति लुकारस्य प्लुतसिद्धिः प्रयोजनम्। एवं द्विर्वचनम् अणचि च अचः परस्य यरः द्वित्वं विकल्पेन विधीयते। द्वित्व संपादनम् अपरं प्रयोजनम्। तृतीयं प्रयोजनं स्वरितत्व संपादनम्। उदात्तादनुदात्तस्य स्वरितः इति स्वरितत्व संपादनम्। एवं रीत्या प्रयोजनत्रये प्रतिपादिते प्रयोजनवादिना ततः प्रत्याख्यानवादी नैतानि सन्ति प्रयोजनानि, एतानि प्रयोजनानि भवितुं नार्हन्ति इति खण्डयितुम् आरभते। तत्र प्रथम प्रयोजनस्य निराकरणं तावत् न सन्ति यदृच्छाः शब्दाः। यदृच्छा शब्दा एव न सन्ति अतः कुतः प्रयोजनम् इति प्रथम प्रयोजनं निराकरोति। प्रत्याहाराण्यके आदिमं सूत्रं भवति ऐवुन्। प्रत्याहाराण्यके किं प्रतिपाद्यते? तत्तद्वर्णानां विशेषरूपेण विचारः क्रियते। तत्र प्रथमतः किमुक्तम्? अकारस्य विवृतोपदेशः आकारग्रहणार्थः। तस्य विवृतोपदेशादन्यत्रापि विवृतोपदेशः नाम धात्वादिस्थस्यापि अकारस्य विवृतत्वोपदेशः कर्तव्यः इति। ततः तत्र विचारः कृतः। माहेश्वरसूत्रेषु वर्णसमाम्नाये यदि व्यक्तिपक्षः स्वीक्रियेत तर्हि अकारव्यक्तीनां भेदेन अनुवृत्तिनिर्देशे अस्य चिलौ इत्यादौ सवर्णग्राहकत्वं न सिद्ध्येत् इति दोषः दर्शितः। तत्परिहाराय वर्णानाम् एकत्वं केनचित् स्थापितं व्यक्तिस्फोटपक्षे, वर्णानां नानात्वं स्थापितं जातिस्फोटपक्षे, जातिस्फोटपक्षः सिद्धान्तितः। एवं रीत्या एते अंशाः ऐवन् सूत्रे प्रतिपादिताः। सर्वत्र जातिनिर्देशः अपेक्ष्यते इति तत्र अंशाः ऐवन् सूत्रे उक्ताः। इदानीं द्वितीयं सूत्रं भवति ऋलिक्। अत्र अस्य सूत्रस्य व्याख्यानम् अध लुकारोपदेशः किमर्थः इति अनेन वचनेन आरभ्यते। कश्चन प्रश्नं करोति, अस्य लुकारोपदेशस्य प्रयोजनं किम् इति।
प्रश्नकर्तुः आशयः कः इति ज्ञातव्यम्। अत्र कथं वर्तते अध लुकारोपदेशः किमर्थः इति। अध शब्दः बह्वर्थकः भवति। मंगल अनंतर आरंभ कार्त्स्न्येषु अधो अध इति किल कोशवचनम्। अध शब्दः मंगलार्थकः एवं प्रश्नार्थकः बहवः अर्थाः वर्तन्ते। अध शब्दानुशासनम् तत्र अध शब्दस्य प्रारम्भः अर्थः। एवं अत्र अध लुकारोपदेशः किमर्थः अत्र अध शब्दस्य को वा अर्थः इत्युक्तौ अत्र नन्विति प्रश्नार्थकः कुतः अत्र लुकारोपदेशः क्रियते किं प्रयोजनम् इति लुकारोपदेशस्य प्रयोजनं पृच्छ्यते। यदा कश्चन प्रश्नकर्ता लुकारोपदेशः किमर्थः इति प्रश्नं कृतवान् तदानीं कश्चन तटस्थः पृच्छति अन्ये वर्णाः सन्ति किल ऐवुन् ऋ लुकारात् पूर्वं वर्णाः सन्ति तेषां वर्णानामपि किञ्चित् प्रयोजनं स्यात्। तेषां वर्णानां प्रयोजनम् अपृष्ट्वा केवलं लुका उपदिष्टस्य लुकारस्यैव प्रयोजनं कुतः पृच्छ्यते। यदि तेषां यत् प्रयोजनं स्यात् तदेव प्रयोजनं एतस्य लुकारस्यापि भवेत्। अतः किं विशेषेण लुकारोपदेशः चोद्यते लुकारोपदेशस्यैव प्रयोजनं कुतः इति कश्चन यदि किञ्चित् अन्येषामपि वर्णानाम् उपदेशः उपदेशे प्रयोजनमस्ति लुकारोपदेशस्यापि तद्भवितुमर्हति इति तटस्थः एवं आक्षेपं कृतवान् प्रश्नकर्तुः उपरि। प्रश्नकर्ता समादधाति लुकारस्यैव कुतः प्रयोजनं पृच्छ्यते इति किल। अन्ये वर्णाः सन्ति सत्यं तद्विषये न पृष्टं कुतः तद्घटिताः शब्दाः असंख्याकाः वर्तन्ते प्रयोजनानि असंख्याकानि वर्तन्ते परन्तु ऋलुक् इति सूत्रे यः लुकारः वर्तते तस्य लुकारस्य अल्पीयांशः प्रयोगाः वर्तन्ते। अल्पीयांशः प्रयोगाः वर्तन्ते। यदि प्रयोगः वर्तते तर्हि केवलं क्लुपिस्थः क्लुप् कथं कृपोरोलः इति किल सूत्रं कृपः रः लः इति। तत्र कृपः रः लः अस्य सूत्रस्य योगद्वयमस्ति। कृपः रः लः इति एकः योगः। कृप वु वुः रः लः इति द्वितीयः योगः। प्रथमयोगस्य को वार्थः कृपेः रेफस्य लकारः भवति। द्वितीययोगस्य कृपेः ऋकारस्य लुकारः भवति इति। एवञ्च कृप् धातोः अनेन द्वितीयेन योगेन लुकारे कृते क्लुप् इति निष्पन्नं भवति। तत्रैव लुकारः उपलभ्यते अन्यत्र कुत्रापि लुकारः नोपलभ्यते।
తత్ర లుకారస్య ఉపలంభేపి తత్ర అచ్కార్య దృష్ట్యా పూర్వత్రా సిద్ధం. తత్ర లత్వస్య అసిద్ధత్వేన రుకార బుద్ధ్యా కార్యాణి తత్ర ప్రవర్తంతే. అతః కిమర్థం లుకారోపదేశః ఇది ప్రశ్నకర్తుః ఆశయः. కృపోరోలః ఇత్యుక్తం కిల. కృపః రేఫస్య లకారः భవతి इति. कल्पते कृपो सामर्थ्ये इति धातुः. लटि प्रथमपुरुषैकवचने पुगन्तलघूपधस्य च इति सूत्रेण गुणे कर्पते इत्यवस्थायां प्रथमयोगेन रेफस्य लकारे कृते कल्पते इति रूपम्. कृपधातोः लिटि प्रथमपुरुषैकवचने चक्रुप् ये इति स्थिते लिटस्थजयो रेशिरेच् तप्रत्ययस्य एष् आदेशः. चक्रुप् ये इति स्थिते अत्र पुगन्तलघूपदस्य च इति गुणः न भवति. कुतः? अपित्सार्वधातुकं ङद्वत् स्यात्. ङिति प्रत्यये परे किङिति च गुणनिषेधः. एवञ्च चक्रुपे एवं स्थिते चक्रुप् ये एवं स्थिते कृपोरोलः द्वितीयः योगः वर्तते. कृपेः यः ऋकारः तस्य यः रेफसदृशः तस्य लः लकारसदृशः भवति. ऋकारस्य लुकारे चक्लुपे इति रूपं तत्र सिद्ध्यति. एवञ्च केवलं क्लुप्. तत्र क्लुप् इत्यत्र लुकारः वर्तते. इदानीं तत्र किमपि अच्कार्यं प्रवर्तनीयम् इति चिन्तयामः. परन्तु तत् अच्कार्यम् असिद्धं भवति. कुतः? पूर्वत्रा सिद्धं. सपादसप्ताध्यायीं प्रति त्रिपाद्यसिद्ध. त्रिपाद्यां पूर्वं प्रति परं शास्त्रम् असिद्धं भवति. त्रिपाद्याम् अच्कार्यदृष्ट्या कृपोरोलः इति लत्वस्य असिद्धत्वेन ऋकारबुद्ध्यैव अच्कार्याणि प्रवर्तन्ते. अतः तदर्थं लुकारोपदेशस्य आवश्यकता नास्ति इति प्रश्नकर्तुः आशयः. लुकारोपदेशः किमर्थः इति. प्रयोजनवादी लुकारोपदेशस्य प्रयोजनानि प्रदर्शयति. त्रीणि प्रयोजनानि प्रदर्शयति. यदृच्छा शब्द अशक्तिजानुकरण प्लुत्याद्यर्थः इति. लुकारोपदेशस्य उपदिष्टस्य लुकारस्य एकं प्रयोजनं यदृच्छा शब्दः. यदृच्छा शब्दः नाम संज्ञाशब्दाः. संज्ञाशब्देषु लुकारः वर्तते. तस्य लुकारस्य अस्त्वप्रयुक्त कार्यसम्पादनम् एकं प्रयोजनम्. द्वितीयं प्रयोजनम् अशक्तिजानुकरणार्थम्. अशक्तिजानुकरणार्थः लुकारोपदेशः. अशक्तिजानुकरणम्. अशक्त्या कश्चित् लुकारघटितम् उच्चारयति तर्हि तत्र लुकारः दृश्यते. तस्य लुकारस्य अच्प्रयुक्त कार्य सिद्ध्यर्थम् अचि वा अचः वा यत् कार्यं प्रवर्तते तस्य कार्यस्य सम्पादनाय लुकारस्य अस्त्वम् अपेक्षते. लुकारस्य अस्त्वं यदि वर्णसमाम्नाये लुकारः वर्तते तदानीमेव सङ्गच्छति. इदं द्वितीयं.
तृतीयं प्लुत्याद्यर्थः प्लुत द्विर्वचन स्वर गुरोरनृतोऽनञ्चस्याप्येकैकस्य प्राचाम् इति प्लुतः अनचि च यरः द्वित्वम् उदात्तादनुदात्तस्य स्वरितः कुत्रचित् स्थलेषु लुकारस्य स्वरितत्वम् इति प्रयोजनवादिना यदृच्छा शब्दाशक्तिजानुकरणार्थ अनुकरण प्लुत्याद्यर्थः इति प्रयोजनत्रयं प्रदर्शितं। प्रथमं प्रयोजनं यदृच्छा शब्दः, यदृच्छा शब्दार्थः लुकारोपदेशः इत्युक्तम्। यदृच्छा इति कथं? यत् इच्छा यदृच्छा, इच्छा पुरुषोदराणि यथोपदिष्टम्, तत्र पुरुषोदरादित्वात् इकारस्य ऋकारः, इकारस्य ऋकारे कृते यदृच्छा, यदृच्छा शब्दः नाम संज्ञा शब्दः। यदृच्छया स्वेच्छया संकेत्यमानः यः शब्दः वर्तते सः यदृच्छा शब्दः। तत्र प्रयोजन संपादनाय अच्कार्य संपादनाय लुकारोपदेशः आवश्यकः। उदाहरणार्थं कस्यचित् लुतकः इति नामकरणं, लुतक इति नामकरणं कृतम् इति चिन्तयामः। तर्हि लुतक इत्यत्र लुकारः वर्तते, कदाचित् केषुचित् प्रयोगेषु अच्कार्यम् अपेक्ष्यते। यदि लुकारस्य अस्त्वं नास्ति तर्हि अस्त्वप्रयुक्तकार्यं न सिद्ध्येत्। अतः यदृच्छा शब्देषु अच्कार्य संपादनार्थम् अस्त्व संपादनाय लुकारः वर्णसमाम्नाये पठितः इति यदृच्छा शब्दस्य व्युत्पत्तिः प्रथमं प्रयोजनम्। अस्य एतत् प्रयोजनं विव्रियते। यदृच्छा शब्दार्थः लुकारोपदेशः इत्युक्तम्। प्रयोजनद्वयं दर्शयामि। लुतक इति कस्यचित् संज्ञा। दधि लुतकाय देहि, मधु लुतकाय देहि इत्युच्यते। तस्मिन् प्रयोगे दधि लुतक एवं वर्तते, लुतकाय एवं वर्तते। इको यणचि इति सूत्रेण यणादेशः कर्तव्यः। इकः स्थाने यन् स्यात् अचिपरे, अचिपरे यणादेशः भवति। दधि लुतकाय, दधय लुतकाय, मध लुतकाय, मधव लुतकाय यणादेशः कर्तव्यः। यदि लुकारः नोपदिष्टः स्यात् तर्हि तस्य अच्प्रत्याहार अनन्तर्गतत्वेन अचः अचि परत्वाभावेन तत्र यणादेशः न भवेत्। अतः अस्त्वप्रयुक्तकार्यसम्पादनम् एकं प्रयोजनम्। एवमेव प्रत्यङ् लुतकाय इति। प्रत्यङ् लुतक ngamo ह्रस्वादचि ngमुन्नित्यम्, ngमः ह्रस्वात् अचि ngमुट् नित्यम्। अनेन सूत्रेण किं विधीयते? ngमुडागमः। प्रत्यङ् आत्मा, प्रत्यङ्गात्मा, ह्रस्वात् परः यः ngम् तदन्तं यत्पदं
ततः ngमुडागमः भवति प्रत्यङ् ह्रस्वात् परः अङ्गं तदन्तं प्रत्यङ् पदं भवति इदानीं ngमुडागमः तत्र कार्यः यदि लुकारस्य अस्त्वं न स्यात् तर्हि तत्र ngमुडागमः न सिद्ध्येत् अतः यदृच्छा शब्दस्थले अस्त्वप्रयुक्त कार्य संपादनाय लुकारोपदेशः अपेक्ष्यते इति प्रथमं प्रयोजनं द्वितीयं प्रयोजनमुच्यते अशक्तिजानुकरणार्थः इति अशक्तिजानुकरणार्थः अशक्तिज अशक्तिः न शक्तिः अशक्तिः शक्तिः नाम साधुशब्दोच्चारण शक्तिः तद्भिन्ना अशक्तिः अत्र नयः अन्यत्वम् अर्थः तत्सादृश्यं तदन्यत्वं तदल्पत्वं विरोधिता अप्राशस्त्यमभावश्चेति नयर्थाः षट् प्रकीर्तिताः प्रकृते नयर्थः अन्यत्वं नयः अर्थः अन्यत्वम् एवञ्च अशक्तिः अशक्तिः नाम साधुशब्दोच्चारणशक्तेः अन्या शक्तिः भिन्ना शक्तिः तया अशक्त्या जातः अशक्तिजः कश्चन शब्दः अर्थात् ऋतक इति वक्तव्यम् ऋकारोच्चारणे तस्य सामर्थ्यं नास्ति साधुशब्दोच्चारणे शक्तिः नास्ति अतः अशक्त्या लुतक इत्याह अयम् इदानीम् अनुक्रियते अयं शब्दः अस्य शब्दस्य अनुकरणं क्रियते तत्र स्थले अस्त्वप्रयुक्तकार्यसङ्ग्रहाय लुकारोपदेशः अपेक्ष्यते इति एतस्य किम् उदाहरणम् एकवारं पश्यामः अशक्त्या लुतक इत्याह लुतक इति काचित् वदति कश्चित् तस्य अनुकरणं करोति ब्राह्मणी लुतक इत्याह इति ब्राह्मणी लुतक अत्र अशक्तिज अनुकरणस्थलम् एतत् पूर्ववत् अत्रापि युको यणचि इति सूत्रेण किं सम्पादनीयम् यणादेशः कर्तव्यः पूर्वं प्रतिपादितं किल यदि अयं लुकारः अच् प्रत्याहारान्तर्गतः न स्यात् तर्हि तस्य अस्त्वं न भवेत् तदानीं यणादेशः न प्राप्नुयात् ब्राह्मणी लुतक इत्याह इति स्थले यणादेशः अच्कार्यं न प्राप्नुयात् एवञ्च अशक्तिजानुकरणस्थले अच्कार्यसम्पादनं लुकारोपदेशस्य द्वितीयं प्रयोजनं तृतीयं प्रयोजनमुक्तं प्लुत्याद्यर्थः इति नाम प्लुत द्विर्वचन स्वरित प्लुतः द्विर्वचनं स्वरितः प्रयोजनत्रयं तृतीय प्रयोजने अवान्तर प्रयोजनानि त्रीणि वर्तन्ते लुकारस्य गुरोरनृतोऽनञ्चस्याप्येकैकस्य प्राचाम् इति सूत्रेण प्लुतसम्पादनम् एकं प्रयोजनं द्वितीयम् अनचि च अचः परस्य यरः द्वित्वं विधीयते कस्मात् परस्य अचः परस्य एवञ्च द्वित्वसम्पादनम् अपरं प्रयोजनं स्वरितः लुकारस्य स्वरितत्वं कार्यं
स्वरितः कर्तव्यः उदात्तादनुदात्तस्य स्वरितः इति। तत्र यदि लुकारः अच् न भवेत् तर्हि स्वरितत्वं न प्राप्नुयात् इति प्लुत्याद्यर्थः। प्लुतसम्पादनं द्विर्वचनसम्पादनम् एवमेव स्वरितसम्पादनम् एवं रीत्या प्रयोजनत्रयम् अवान्तररूपेण प्रयोजनत्रयं तृतीयप्रयोजने उक्तं वर्तते। प्लुत्याद्यर्थः इत्युक्तं किल, तत्र प्लुतः एकम् अवान्तरप्रयोजनं। कथं प्लुतसिद्धिः तत्र कर्तव्या? कुत्र? क्लुप्तशिखः इति एकम् उदाहरणं स्वीकुर्मः। क्लुप्ता शिखा यस्य सः क्लुप्तशिखः। कृप् धातोः अन्तर्भावितन्यर्थात् कर्मणि क्तप्रत्ययः। क्लुप्ता शिखा यस्य क्लुप्तशिखा। इदानीम् अत्र लुकारस्य प्लुतः कर्तव्यः। गुरोरनृतोऽनञ्चस्यापि एकैकस्य प्राचाम्। गुरोरनृतः ऋकारभिन्नस्य गुरोः प्लुतः कर्तव्यः। दूराद्धूते यद्वाक्यं तस्य गुरोः। किम् उदाहरणं दत्तं? देवदत्त, देवदत्ता, एवं रीत्या तत्र उदाहरणानि दत्तानि। इदानीं प्रकृते क्लुप्तशिखः क्ल लुकारः, तस्य किं कर्तव्यं? प्लुतः कर्तव्यः। प्लुतः लुकारस्य प्लुतः कर्तव्यः। लुकारस्य प्लुतः केन सूत्रेण? गुरोरनृतोऽनञ्चस्याप्येकैकस्य प्राचाम्। यत्र ह्रस्वदीर्घप्लुतशब्दाभ्याम् अज् विधीयते तत्र अचः इति पदम् उपतिष्ठति। नाम कस्य स्वरः भवति? स्वरितः भवति, अचः भवति। इदानीम् अयं लुकारः वर्णसमाम्नाये यदि नोपदिश्येत तर्हि लुकारस्य अस्त्वं नास्ति। तर्हि लुकारस्य प्लुतः न भवेत्। अयं दोषः। तत्र प्लुतसम्पादनाय लुकारोपदेशः आवश्यकः इति एकम् अवान्तरप्रयोजनम्। अस्मिन् अवान्तरप्रयोजने एका शङ्का उदेति। पूर्वत्रा सिद्धम् इति वर्तते। पूर्वं यद्वर्तते तत्सर्वं सपादसप्ताध्यायी इति व्यवह्रियते। सपादसप्ताध्यायीस्थदृष्ट्या कार्यदृष्ट्या त्रिपादीस्थम् असिद्धं भवति। सपादसप्ताध्यायीं प्रति त्रिपाद्यसिद्धा। त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रम् असिद्धं भवति। पूर्वं भवतैव उक्तम् अच्कार्यदृष्ट्या कृपोरोलः इति लत्वम् असिद्धं भवति। अतः क्लुप्तशिखः इत्यत्र ऋकारबुद्ध्यैव तत्र कार्यं प्रवर्तते किल। अतः एतत् कथं प्रयोजनं भवितुमर्हति इति प्रश्नः। कृपोरोलः इति सूत्रं त्रिपाद्यां कुत्र वर्तते? गुरोरनृतः इति सूत्रं त्रिपाद्यां कुत्र वर्तते इति परिशीलनीयम्। त्रिपाद्यां कृपोरोलः इति पूर्वं वर्तते। गुरोरनृतः इति सूत्रं तावत् अनन्तरं वर्तते। अतः अत्र लत्वस्य असिद्धत्वं नास्ति। यदि लत्वस्य असिद्धत्वं नास्ति तर्हि ऋकारबुद्ध्या अस्त्वप्रयुक्तकार्यस्य प्राप्तिरेव नास्ति इति तदर्थं लुकारोपदेशः अवश्यं कर्तव्यः। द्वितीयम् अवान्तरप्रयोजनम् उच्यते
ద్విర్వచనం इति। क्लुप्तः कृपधातोः तत्र तप्रत्यये क्लुप्त इत्यत्र अनचिच इति सूत्रेण द्वित्वं कर्तव्यम्। अचः परस्य यरः द्वित्वं विधीयते न त्वचि। अनचिच इत्यत्र अनच् इति वर्तते किल, पर्युदासो वा प्रसज्य प्रतिषेधो वा स्मर्यते वा? अनच् इति प्रसज्य प्रतिषेधः। यदि पर्युदासः स्यात् तद्भिन्नत्वं तद्भिन्ने तत्सदृशे नाम यत्किंचित् परत्वम् अपेक्ष्यते। तदानीं रामात् इत्यादौ अवसानस्य द्वित्वं न भवेत्। अतः अनच् इति प्रसज्य प्रतिषेधः। प्रकृते अनचि च अचः परस्य यरः विकल्पेन द्वित्वं विधीयते। क्लुप्तः क्ल इति लुकारः वर्तते, तदनन्तरं पकारः यर् वर्तते। यदि पकारः अच्परः भवति चेत् तदानीमेव पकारस्य द्वित्वं प्राप्नुयात्। अतः क्लुप्तः पकारद्वयम्। अत्र अचः परस्य यरः द्वित्वसम्पादनाय लुकारस्य अष्ट्वसम्पादनार्थं लुकारोपदेशः वर्णसमाम्नाये आवश्यकः इति द्वितीयम् अवान्तरप्रयोजनम्। स्वरः अवान्तरप्रयोजनेषु तृतीयं प्रयोजनं। स्वरः कुत्र? प्रक्लुप्तः। प्रक्लुप्तः कृपधातोः अन्तर्भावितन्यर्थात् कर्मणि तप्रत्ययः। ततः प्रशब्देन क्लुप्तः इत्यस्य कुगतिप्रादयः इति तत्पुरुषसमासः। प्रा इति वस्तुतः आद्युदात्तः, निपाताः आद्युदात्ताः, उपसर्गाश्च अभिवर्ज्यम्, निपाताः आद्युदात्ताः। अतः प्रा इति उदात्तः भवति। समासानन्तरं समासः कुगतिप्रादयः इति सूत्रेण समासे कृते समासस्य अन्तोदात्तत्वं प्राप्नोति। गतिरनन्तरः तेन सूत्रेण पूर्वपद प्रकृतिस्वरेण प्रा इति पुनः उदात्त एव भवति। इदानीं प्रक्लुप्त उदात्तादनुदात्तस्य स्वरितः इति। उदात्तादनुदात्तस्य स्वरितः। उदात्तात् परस्य अनुदात्तस्य किं विधीयते? स्वरितत्वं विधीयते। यदि लुकारः अच् न भवेत्, अत्र अचः इति परिभाषाया अचः इति पदम् उपतिष्ठते। स्वरितत्वं कस्य भवति? अचः प्रवर्तते। यदि लुकारस्य अष्ट्वं न स्यात् तर्हि स्वरितत्वं न सिद्ध्येत् इति एवं रीत्या प्रयोजनवादिना मुख्यानि त्रीणि प्रयोजनानि उक्तानि। यदृच्छा शब्द अशक्तिजानुकरण पृच्छाद्यर्थः इति। कश्चन नैतानि सन्ति प्रयोजनानि इत्युक्त्वा एतानि प्रयोजनानि प्रत्याचष्टे। प्रथमतः प्रथमं प्रयोजनं यद्वर्तते यदृच्छा शब्दार्थः लुकारोपदेशः इति यत् प्रयोजनमुक्तं तत् प्रयोजनं प्रत्याख्यायते न्याय्यभावात् कल्पनं संज्ञादिषु इति वार्तिकेन। न्याय्यभावात् कल्पनं संज्ञादिषु इति। अस्य वार्तिकस्य व्याख्याद्वयं दृश्यते। प्रथमव्याख्यानेन मया विव्रियते न्याय्यभावात्
न्यायः तस्य न्यायादनपेतः न्याय्यः न्यायादनपेतः न्याय्यः धर्मपद्यर्थ न्यायादनपेते धर्मपद्यर्थ न्यायात् अनपेते न्यायादनपेतः न्याय्यः इति न्याय्यभावात् नाम न्याय्यत्वात् इत्यर्थः। अत्र न्याय्यभावात् अयमेव न्याय्यः इति। कः न्याय्यः न्यायादनपेतः इत्युक्तं किल? कथम् इत्युक्तौ एकादशे अहनि पिता नाम कुर्यात्। कृतः कृदन्तः न्याय्यः भवति कृतं न तद्धितम् इति। कृदन्तस्य एव कृदन्त एव तत्र नामत्वेन कृदन्तः ग्राह्यः इति। इदानीम् अनेन स्मृतिवचनेन न्याय्यः कः भवति इति चिन्तनीयम्। ऋतकः ऋतिः सौत्रः धातुः तस्मात् कः औणादिके क्वन् प्रत्यये ऋतकः इति रूपं भवति। एवञ्च न्यायादनपेतः कः भवति? ऋतकशब्दः भवति। ऋतकशब्दस्यैव साधुत्वं न तु लुतकशब्दः। अतः शास्त्रीयकार्यप्रवृत्तिः कुत्र प्रवर्तते? ऋतकशब्दे प्रवर्तते न तु लुतकशब्दे। अतः लुतकशब्दः स्मृतिवचन अननुगतः, अतः सः असाधुः भवति। संज्ञाशब्देषु लुतकशब्द एव नास्ति, अतः एतत् प्रयोजनं न भवति इति। न्याय्यभावात् इत्यत्र न्यायादनपेतः नाम स्मृतिवचनात् अनपेतत्वम् इति व्याख्यानं स्वीकृतम्। इदानीं न्यायादनपेतत्वं नाम शास्त्र अनन्वितत्वम् इति। शास्त्र न्यायाद् अपेतत्वं शास्त्र अनन्वितत्वं, न्यायादनपेतत्वं शास्त्र अन्वितः यः भवति स एव ग्राह्यः। प्रकृते लुतकशब्दः शास्त्रीयः न भवति। कुतः? ऋतिः सौत्रः धातुः तस्मात् औणादिकप्रत्यये कस्य निष्पत्तिः भवति? ऋतकशब्दस्य निष्पत्तिः भवति। अतः न्याय्यः नाम शास्त्रान्वितः कः भवति? ऋतकशब्द एव भवति न तु लुतकशब्दः। एवञ्च लुतकशब्दे लुकारस्य अच्कार्य संपादनाय लुकारोपदेशस्य अपेक्षा नास्ति इति। एवं रीत्या न्याय्यभावात् इत्यत्र व्याख्याद्वयं प्रदर्शितम्। न्याय्यभावात् इति किल? तत्र व्याख्याद्वयं यत् प्रदर्शितं तत्र कः भेदः? प्रथमं व्याख्यानं तत्र किं वर्तते? कृतं न तद्धितम् इति। कृदन्त एव तत्र संज्ञाशब्दः भवितुमर्हति, न तद्धितान्तः इति किल? द्वितीयं व्याख्यानं भवति शास्त्रान्वितं तस्यैव साधुत्वम् इति। अनयोः व्याख्यानयोः को वा भेदः इत्युक्तौ प्रथम व्याख्यानुसारेण लुतकशब्द एव नास्ति, अतः तदर्थं लुकारोपदेशः नापेक्ष्यते इति। द्वितीय व्याख्याने को वा विशेषः? लुतकशब्दः अस्ति, परन्तु तस्य लुतकशब्दस्य साधुत्वं नास्ति इति अनयोः व्याख्यानयोः वैलक्षण्यं वर्तते। इदानीं ऋतकशब्देन लुतकशब्दस्य निवृत्तिः जाता।
अथवा लुतकशब्दः असाधुः। एवं स्थिते पुनः प्रयोजनवादी प्रयोजनान्तरं दर्शयति। लुपिड लुपिड्ड इति शब्दद्वयं, संज्ञाशब्दद्वयं। लुपिड लुपिड्ड इति संज्ञाशब्दौ तत्र लुकारस्य अच्कार्यसम्पादनाय लुकारोपदेशः आवश्यकः किल इति। सः अत्र किमुक्तम्? अत्र अयं तर्हि यदृच्छः शब्दः अपरिहार्यः। पूर्वं तावत् ऋतकशब्देन लुतकशब्दस्य निवृत्तिः, परन्तु अत्र लुपिड लुपिड्ड शब्दयोः निवृत्तिः नास्ति। एवञ्च अत्र संज्ञाशब्दे अच्कार्यसम्पादनं लुकारोपदेशस्य प्रयोजनम् इति प्रयोजने सम्पादिते पुनः तस्य प्रत्याख्यानं करोति। लुपिड लुपिड्ड इति किल शब्दद्वयम् उक्तम्। वस्तुतः रुधातोः उणादयो बहुलम् इति बहुलग्रहणात् फिड इति प्रत्ययः, फिड्ड इति प्रत्ययः, नाम रुफिड रुफिड्ड इति शब्दद्वयम्, तयोरेव साधुत्वम्। आभ्यां शब्दाभ्यां लुफिड शब्दस्य निवृत्तिः भवति, एवमेव लुफिड्ड शब्दस्यापि निवृत्तिः भवति। ततश्च लुफिड लुफिड्ड शब्दयोः असाधुत्वेन अथवा तयोरभावेन तदर्थं लुकारोपदेशः नापेक्ष्यते इति तृतीयं प्रयोजनं तत्र निरस्तम्। इदानीं प्रथमं प्रयोजनं किम् इत्युक्तौ यदृच्छशब्दार्थः इत्युक्तम्। तत् प्रयोजनं निराक्रियते। कथं? न सन्ति यदृच्छशब्दाः इति। पूर्वं किम् उक्तं? चतुष्टये शब्दानां प्रवृत्तिः, जातिशब्दाः, गुणशब्दाः, क्रियाशब्दाः, यदृच्छशब्दाः इति। इदानीम् उच्यते त्रये शब्दानां प्रवृत्तिः, जातिशब्दाः, गुणशब्दाः, क्रियाशब्दाः। यदृच्छशब्दाः न सन्ति। अतः यदृच्छशब्दानाम् अभावेन यदृच्छशब्द घटक लुकारस्य अच्कार्य संपादनाय लुकारोपदेशस्य अपेक्षा नास्ति। इदानीं प्रयोजनवादी तत्र पृच्छति सन्तीति यदृच्छशब्दाः इति। यदृच्छशब्दानां सत्वे प्रयोजनम् उक्तं। भवता किमुच्यते? यदृच्छशब्दाः न सन्ति इति असत्वं स्वीकृत्य प्रयोजनं निराकरोति। कथम् एतत् सङ्गच्छते इति प्रश्नः क्रियते। यदृच्छशब्दाः न सन्ति इति पक्षः स्वीकृतः, परन्तु लुकारोपदेश प्रयोजनं कस्मिन् पक्षे उक्तं? यदृच्छशब्दाः सन्ति इति। कथम् एतत् सङ्गच्छते? सन्ति इति प्रयोजनं, न सन्ति इति परिहारः इति। अतः प्रयोजन निराकरणं नोचितम् इति एवं वदति। एवमेव ऋतकशब्दः वर्तते क्रियाप्रवृत्तिनिमित्तकः। लुतकशब्दः अन्यः भवति। एवञ्च प्रवृत्तिनिमित्तभेदेन ऋतकशब्देन लुतकशब्दस्य निवृत्तिः कथम् इति अन्यः प्रश्नः। प्रथमः सन्ति इति, अनन्तरं न सन्ति इति कथं सङ्गच्छते इति शङ्का क्रियते। तर्हि
प्रत्याख्यानवादी वदति पक्षान्तरैरपि परिहाराः भवन्ति। प्रयोजनं सन्तीति पक्षे उक्तं, न सन्तीति पक्षे प्रयोजनं निराक्रियते। एतादृशाः ग्रन्थसन्दर्भाः भाष्ये बहुत्र दृश्यन्ते। अनुदित सवर्णस्य च प्रत्ययः तत्र व्यक्तिपक्षमवलम्ब्य अन्ग्रहणम् आवश्यकम् इत्युक्तम्। जातिपक्षमवलम्ब्य अन्ग्रहणं प्रत्याख्यातम्। स्वरूपाणाम् एकशेष एकविभक्तौ एकशेषः आरब्धः। द्रव्यपक्षमवलम्ब्य एकशेषः स्वीकृतः। जातिपक्षमाश्रित्य एकशेषः प्रत्याख्यातः। एवं रीत्या बहवः ग्रन्थसन्दर्भाः उपलभ्यन्ते। अतः सन्तीति प्रयोजनं न सन्तीति निराकरणञ्च सङ्गच्छते एव। एवञ्च यदृच्छाशब्दार्थः लुकारोपदेशः इति यदुक्तं तत् नोचितम् इति। एवमेव ऋतक लुतक अनयोः समानप्रवृत्तिनिमित्तकत्वेन ऋतकशब्देन लुतकशब्दस्यापि निवृत्तिः भवति। अतः यदृच्छाशब्देषु अच्कार्यसम्पादनाय लुकारोपदेशस्य आवश्यकता नास्तीति प्रत्याख्यात्र प्रथमं प्रयोजनं निराकृतम्।